प्रदेश संस्कृत संस्थानं निरन्तरं निखिले अपि उत्तरप्रदेशे संस्कृतस्य ध्वजं समुन्नेतुं विविधाः योजनाः सञ्चालयति। तासु अन्यतमा काचित् विशिष्टा ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजना तस्याः एव अंतर्गतानां सितंबर मासीयाः कक्षाणां माध्यमेन आयोज्यते प्रेरणासत्रम् इदम्। अस्य सत्रस्य विषयः अस्ति संस्कृते जीवकानाम् अवसरः इत्येतं विषयम् अधिकृत्य इदं सत्रं भविष्यति। सत्रे अस्मिन् भवतीनां च अहं हार्दं स्वागतम् अभिनन्दनं च करोमि। यथा अद्य अस्माकं सौभाग्यं वर्तते यत् संस्कृतस्य परम विद्वांसाः अस्माकं मध्ये समागताः सन्ति। एते महाभागाः देहल्यां स्थिते न्यू अशोक नगरे राजकीय उच्च माध्यमिक बाल विद्यालये आचार्य पदं समलङ्कुर्वन्ति। अतः महोदयः अहं भवतां हार्दं स्वागतम् अभिनन्दनं च करोमि। यथा वयं जानीमः एव कस्यचित् कार्यक्रमस्य शुभारम्भः भगवतः नाम स्मरणं कृत्वा एव भवति। यथा महर्षि पतञ्जलिना उक्तमेव मंगलादीनि हि शास्त्राणि प्रथन्ते। तां परम्पराम् अनुसृत्य लौकिक मंगलाचरण निमित्तम् अहं कल्पना खोपे भगिनीम् आह्वयामि। अत्र आगत्य भगिनी मंगलाचरणम् आचरन्तु इति कल्पना भगिनी। नमो नमः सर्वेभ्यः। नमो नमः। अहं श्री गणेश पंचरत्न वंदना स्तोत्रम श्री आदि शंकराचार्य। कृपया मुखमपि दर्शयन्तु सर्वे येषां प्रस्तुतिः अत्र सन्ति। दर्शयामि अहम् अधुना। पुनः वदामि अहं श्री गणेश पंचरत्न वंदना श्री आदि शंकराचार्य कृत अधुना अहं प्रस्तौमि। जय गणेश जय गणेश जय गणेश पाहि मां। जय गणेश जय गणेश जय गणेश रक्ष मां। जय गणेश जय गणेश जय गणेश पाहि मां। जय गणेश जय गणेश जय गणेश रक्ष मां। मुदाकरात् मोदकं सदा विमुक्ति साधकं कलाधरावतंसकं विलासी लोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं नताशुभाशुनाशकं नमामि तं विनायकं। न ते तराति भीकरं न बोधितार्कभास्वरम् नमस्तुरारि निर्जरं नताधिकापदुध्वरम् सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरम् दरेदरोदरं वरं वरेपवक्त्रमक्षरम् कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्वरोमि भास्वरम् अकिञ्चनार्ति भार्जनं चिरन्तनोक्तिभाजनम् पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणं धनञ्जयादिभूषणम् कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीन मन्तराय कृन्तनम् हृदन्तरे निरन्तरं वसन्तमेव योगिना तमेकदन्तमेव तं विचिन्तयामि सन्ततम्
महागणेश पञ्चरत्न मादरेण योऽन्वहम् प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् अरोगतामर्दोषतां सुसाहितीं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात् जय गणेश जय गणेश पाहि मां जय गणेश जय गणेश रक्ष मां जय गणेश रक्ष मां जय गणेश रक्ष मां जय गणेश रक्ष माम् इति श्री गणेश पञ्चरत्नवन्दना स्तोत्रं सम्पूर्णं। धन्यवादाः सर्वेभ्यः। धन्यवादाः भगिन्यै, बहुशः धन्यवादाः। अस्मिन् क्रमे संस्थानस्य गाथां प्रस्तोतुम् अहम् अनुराधा कात्यायन भगिनीम् आह्वयामि। भगिनी अत्र आगत्य संस्थान गाथां प्रस्तौतु इति। अनुराधा भगिनी। हरि ओम्। अन्तर्जालीय समस्या कारणेन सा इदानीं न योजितवती। पूर्वम् इदानीमेव मेसेज् कृतवती। अस्तु सुषमा महोदया कार्य। अस्तु, तर्हि सुषमा भगिनी आगच्छन्तु। जी महोदया, नमो नमः। संस्थान गीतिका गाना है ना महोदया? आम कार्यते। जी जी। श्रुति सार भार विचार हारं ग्राहयत् प्रतिपलमलं निज संस्कृतिं जनमोहिनीं संवर्धयत् कविकुलकलम् ऋषिमुनि महापुरुषादिभूषित संस्कृतं जनयत् श्रुतं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् वसुधादिकविकमनीय रचना सारकं गुणिमन्दिरं भवभूति पञ्चम वेद भारत भाव भावन चन्दिरम् कवि कालिदास कलाकलापं दर्शयत् कवि संश्रितं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् प्राकृत कवित्व विकासकं मृदुपालिकव्यविभावकं पुरुषार्थ पथ संसर्जकं प्रादेशिकं गुरुदर्शकम् भाषा प्रसारण धर्मलीनमलौकिकं बुध भावितं संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् योग प्रयोग पुरोहितादिसुराष्टवैभव रक्षकम् निद्रानिमीलित चक्षुषां द्रुतमेव नेत्र विमोचकम् साहित्य दर्शन मूल भित्ति नवीन कवि गुण शोधकम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम् संस्थानमेतज्जयतु भुवि उत्तरप्रदेशजमद्भुतम्। धन्यवाद महोदय, नमो नमः। धन्यवादाः भगिन्यै, सुमधुर रयि भवती
संस्थानगीतिकां गीतवत्यै अतः बहु बहु साधुवादाः। प्रणतिभावै व्याहरामः स्वागतं शुभवन्दनं समागतानां वाक्पुष्पैः स्वागतं परिचयं च कर्तुम् अस्माकं समन्वयकाः आचार्याः धीरज मैठाणी महाभागाः सादरं प्रार्थयन्ते यत् अभ्यागतानां स्वागतं परिचयं च कुर्वन्तु इति। धीरज मैठाणी महाभागाः। वागीशाद्या सुमनसा सर्वार्थानामुपक्रमे यं नत्वा कृतिकृत्या स्युस्तं नमामि गजाननम् तं नमामि गजाननम्। अद्य उत्तरप्रदेश संस्कृत संस्थानेन सञ्चालितायाः ऑनलाइन प्रशिक्षण एवं पाठ्यक्रम निर्माण योजनायाः अन्तर्गतानां सद्यस्क भाषा शिक्षण कक्षाणां परतया समायोजिते अस्मिन् प्रेरणासत्रे भवतां सर्वेषां सर्वासां च हृद्यं स्वागतम् अभिनन्दनं च। अद्य अस्माकं महत् सौभाग्यं यदस्मिन् सत्रे मैनपुर जनपद वास्तव्य आचार्य लव शुक्ल महोदय समागता वर्तते। श्रीमन्तः आचार्याः तावत् सोनभद्रस्थ जनपदे डीएवी महाविद्यालये 5 वर्षाणि अध्यापनं कार्यं विधाय साम्प्रतं राष्ट्रस्य राजधान्यां स्थिते एकस्मिन् राजकीय विद्यालये संस्कृतस्य सेवां कुर्वाणाः विद्यन्ते। एतत् एषः महोदयस्य औपचारिकः परिचयः। एतदतिरिच्य संस्कृतसेवायां महोदय बहुत्र व्यापृतः भवति। अस्माकमेव संस्थानस्य एका तत्र संस्कृत प्रतिभान्वेषण इति योजना वर्तते। तत्रापि महोदय प्रबन्धकरूपेण महान् कार्याणि साधितवान्। श्रीमतां तावत् संस्थानपरतया सत्रस्यास्य समायोजकानां परतया हृद्यं स्वागतम् अभिनन्दनं च व्याहरामि। एतस्मिन्नेव क्रमे सत्रस्यास्य तकनीकी माध्यमेन या सञ्चालनं करोति संस्कृत प्रतिभा खोज इत्यस्यां योजनायां निर्णायकरूपेण कार्यं साधयति। सत्रस्यास्य प्रबन्धकानां निवेदकानां नेतृत्वं निर्वहति तादृशी डॉक्टर स्तुति गोस्वामी। तदीयमपि हृद्यं स्वागतम् अभिनन्दनम्। सत्रमिदं कुशलतया यः सञ्चालयति सर्वदेव संस्कृत सेवायां निमग्ना भवति तादृशी मीना कुमारी महोदया अपि सादरम् अभिनन्द्यते। गणेश पंचरत्न वंदनया मंगलाचरणं विधाय या शुभारंभं कृतवती तादृशी कल्पना कोपे महोदया अथ च अनुराधा कात्यायन महोदया सुषमा अग्रवाला एतेषामपि प्रतिभागिनां हृद्यं स्वागतम्। अस्मिन्नेव ये योजकाः अस्माकं प्रशिक्षकाः विद्यन्ते तेषु सिद्धार्थनगर वास्तव्य संस्कृत भाषा शिक्षणे अत्यन्तं प्रवीणा श्रीमती अनीता वर्म महोदया अथ च संस्कृत दीपं सदैव प्रज्वालयन्ती संस्कृत सेवायां तत्परा श्रीमती दीपमाला महोदया अपि अत्र विद्यते। तदीयमपि हार्दिकं स्वागतम् अभिनन्दनं व्याहरामि। सर्वदेव नूतनं ज्ञानं प्राप्तुं प्रयतमानः अस्माकमेव अत्यन्त आत्मीय प्रशिक्षकः विष्णुकुमार पाठक महोदय अपि अस्मिन् गणे वर्तते। तदीयमपि हृद्यं स्वागतम् अभिनन्दनं व्याहरामि।
अथ च अस्माकं गृहे गृहे संस्कृतम् इत्यस्याः योजनायाः प्रदेश समन्वयक डॉक्टर अनिल गौतम महोदय अपि अत्र दृश्यते। महोदयस्यापि अस्मिन् सत्रे स्वागतं व्याहरामि। भवताम् उपस्थित्य इदं सत्रं गौरवं प्राप्नोत्। एतेषामेव येषां प्रशिक्षकाणां नामानि उच्चारितवान्, तेषां ये शिक्षार्थिनः अत्र विद्यन्ते तेषां सर्वेषामपि एकतन्त्रेण प्रणतिपूर्वकम् अहं सादरम् अभिनन्दनं व्याहरामि। वस्तुतः इयं योजना उत्तरप्रदेशस्य कश्चन विशेषः उपक्रमः, यस्य मुख्यं प्रयोजनं संस्कृतभाषायाः प्रचार एव न, अपि तु संस्कृतम् अस्माकं दैनन्दिनजीवने व्यावहारिकरूपेण प्रतिष्ठिता भवेत्। तदर्थम् इयं योजना विशिष्यते। योजनायाः अन्तर्गतं वयं प्रत्येकस्मिन् गृहे संस्कृतभाषायाः वातावरणं निर्मातुं प्रतिबद्धाः स्मः। परिवारस्य सदस्याः नित्यजीवने लघुवाक्यानि प्रयुञ्जमानाः संस्कृतेन संवादं कुर्युः। संस्कृतवार्तालापशिबिराणां समायोजनं भवेत्, यत्र जनाः सरलवाक्यानां प्रयोगं ज्ञात्वा आत्मविश्वासेन संस्कृतं भाषितुं शक्नुयुः। इत्येतदेव प्रयोजनं समाधृत्य इयं योजना प्रवर्तते। केवलं भाषाज्ञानम् एव न, अपि तु संस्कृतसंस्कृत्या सह सम्बन्धः अत्र संस्थाप्यते। यथा अत्र गणेश पञ्चरत्नस्तुत्या अस्माभिः सर्वैरपि ज्ञातं, श्लोकाः, गीतानि, सुभाषितानि च गृहे गृहे अभ्यसेरन् एतेन संस्कृतभाषायाः माधुर्यं, संस्कृतेः गौरवं जनाः अनुभवेयुः। योजना केवलं शास्त्रीय संस्कृतपर्यन्तं सीमिता नास्ति इयम्, अपि तु दैनन्दिनजीवने प्रयुञ्जमानं व्यवहारिकं संस्कृतमपि प्रोत्साहते। तो एवं संस्कृतमयं जीवनं प्रतिष्ठापयितुम् इयं योजना विशेषेण उत्साहेन अस्माकं सर्वैरपि प्रशिक्षकैः सञ्चाल्यते। अस्मिन् सत्रे श्रीमन्तः ये अद्य अस्माभिः माता सौभाग्येन प्राप्ताः सन्ति, तेषां योगदानं न केवलं अस्मिन् प्रेरणा सत्रे विद्यते, अपि तु अस्माकम् अपरा या योजना अस्ति संस्कृत प्रतिभा खोज इति नाम्ना प्रथिता, तत्रापि महोदयस्य महन्तं योगदानं समवाप्य वयं सर्वेपि धन्यताम् अनुभवामः। भारतीय संस्कृति ज्ञानयोः मूलस्रोतः संस्कृतमिति आधुनिक शिक्षा व्यवस्थायां तु या शनैः शनैः उपेक्षिता दृश्यते। तो विद्यार्थिषु नूतन भाषाणां नवानां च विषयाणाम् आकर्षणेन ते संस्कृताध्ययनं परित्यजन्ति। फलतः अस्य भाषायाः महत्त्वं नित्यं ह्रासं प्राप्नोति। एतादृशे कठिन समये उत्तर प्रदेश संस्कृत संस्थानस्य संस्कृत प्रतिभा खोज नामिका प्रतियोगिता या लव शुक्ल सदृशानां महोदयानां सहयोगेन सञ्चाल्यते, सा नूतन शक्तिकरणरूपेण समुत्थिता वर्तते। सा केवलं विद्यार्थिनां प्रतिभायाः प्रदर्शनाय एव न, अपि तु संस्कृतभाषायाः पुनर्जीवनाय सशक्तं प्रयत्नोऽपि विद्यते। अस्य आयोजनस्य प्रारम्भे भारतदेशे संस्कृताधारित प्रतियोगितानां स्थितिः अत्यन्तं नैराश्यजन्या आसीत्। विद्यालयेषु संस्कृतं केवलं वैकल्पिकरूपेण गण्यते स्म, किन्तु एषा परिस्थितिः अवसररूपेण स्वीकृता, विस्तृतयोजना विन्यस्तीकृता अस्माकं प्रशासनिक अधिकारिणा श्रीमता जगदानंद झावर्येण। सर्वेषु अपि जनपदेषु मण्डलेषु जालं विस्तीर्य संस्कृत बीजस्य प्रसारणं कृतं। योजनायाः पारदर्शितायै विशेषा जालपुटा निर्मिता। आवेदनं, परीक्षातिथयः, परिणामः, निर्देशः सर्वे ऑनलाइन रूपेण तत्र समुपलब्धाः।
ग्रामीण क्षेत्रे स्वभी सुलभतया उपयोगाय पटला सरला करता। तो आदौ सर्व दुर्बलता अंतर्जाल बाधा दत्तांश सुरक्षाया समस्या समुत्पन्ना, किंतु प्रशिक्षकेण तदानीन्तन समस्या अपरता। तो आयोजनमिदं विविध रूपेण निवेशितं। गीता प्रतियोगिता, भाषणं, सामान्य ज्ञानं, श्रुतलेखं, ग्रन्थानां कंठस्थीकरणम् इत्येतत् सर्वं तत्र समायोजितं। तस्मिन् अस्माकम् अद्यतन सत्रस्य मुख्य वक्तॄणां श्रीमतां लव महोदय शुक्ल महोदयानाम् अत्यन्तं तत्र सहयोगः विद्यते। पुनः भवता कृते अस्मै पुरुषार्थाय हार्दिकानि अभिनन्दनानि वयं व्याहरामः। यथा अस्माकम् अस्य प्रेरणा सत्रस्य अद्यतनं शीर्षकं विद्यते यत् संस्कृते आजीविकानाम् अवसराः। संस्कृतभाषा केवलं प्राचीन भारतीय संस्कृते आधारः एव नास्ति, अपितु अद्यतन युगस्यापि नूतन द्वाराणाम् उद्घाटनम्। अद्यतन युगस्य नूतन द्वाराणि उद्घाटयति इदं संस्कृतम्। अद्य वैश्विकरण काले लोकाः न केवलं सांस्कृतिक गौरवाय संस्कृतम् अधीयन्ते, अपितु व्यावसायिक जीवनस्य विविध क्षेत्रेष्वपि अस्य उपादेयतुं दृश्यमानमिति आदृत्य प्रवर्तन्ते। तत्र शिक्षा क्षेत्रे संस्कृतस्य अध्यापनम्, अनुवादकार्यं, पाण्डुलिपीनां संशोधनम् इत्येतेषु अपार क्षेत्रेषु विश्वविद्यालये महाविद्यालयेषु च संस्कृत शिक्षकाणाम् आवश्यकता निरन्तरं प्रवर्तते। अनुसंधान क्षेत्रं यदा वयं पश्यामश्चेत् आयुर्वेदे, योगे, ज्योतिषे, गणिते, वास्तुशास्त्रे असंख्याः संस्कृतनिष्ठाः ग्रन्थाः विद्यन्ते। तेषाम् आधुनिक परिप्रेक्ष्ये का उपादेयता इत्येतद् विषयमाधृत्य अनेकानि क्षेत्राणि तत्र उत्सृज श्रेष्ठानि भवन्ति संस्कृतं व्यावसायिक रूपेण कर्तुम्। आधुनिक संचार माध्यमे स्वपि संस्कृतस्य उपयोगः दरीदृश्यते। पत्रादिषु, आकाशवाणी, दूरदर्शनम् इत्यादिषु नूतनेष्वपि माध्यमेषु संस्कृतवाचकानां लेखकानां बहवः अवसराः तत्र समुत्पद्यन्ते। अन्ताराष्ट्रीय स्तरे अपि 20-100 देशे संख्यकेषु देशेष्वपि संस्कृतस्य कार्यं विद्यते। तत्रापि जनानां महती अपेक्षा विद्यते। इत्येतान् सर्वान् अपि अंशान् समाधृत्य सेप्टेम्बर् मासीयेषु प्रेरणा समायोज्यमानेषु प्रेरणा सत्रेषु अयं विषयः समुपस्थापितः। अत्र बहूनां विदुषां वयं वचनं पाथेयरूपेण स्वीकृत्य पुनः तन्निमित्तम् अस्माभिः किं कर्तुं शक्यते इत्येतत् उद्दिश्य सत्रेऽस्मिन् एषः विषयः समुपस्थापितः। पुनः अन्ते अहम् एकेन पद्येन तावत् अभिनन्दनं व्याहृत्य विरन्तुम् इच्छामि। लव शुक्लो नैनपुर्यां जातो विद्या निधि शुभः, काश्यां लब्ध्वा चाचार्यं शिक्षाशास्त्रपि सशकृत्, सोनभद्रेऽध्यापयत् पूर्वं 5 वर्षाणि निष्ठया, अद्य राजधानीस्थे विद्यालये सेवां करोति बुधः। भवतां हृदयम् अभिनन्दनम्। प्रेरणा सत्रे लव शुक्ल प्रवक्ता प्रेरणा निधि शिक्षयन् साधकान् सर्वान् दीपयत्याशयामनः। तकनिक्यां स्तुति गोस्वामी लेखन फलकादिषु यथा योग्यं समारंभे यशो अस्य संप्रवर्धते। मीना कुमारी सत्रे तु संचालनं करोति या तस्या स्वरेण सौम्येन हर्षयन्ति समागताः। कल्पना गणपत्यर्थं गायति स्तोत्रमादरात्, अनुराधा च गीतिकां संस्थानस्य प्रवर्तयेत्। सुषमा स्वागत गीतेन हृदयानन्दकारिणी, अनिता वर्मणा शेषे कृतज्ञतां निवेदयेत्। दीपमाला पठेत् शान्तिं मंत्ररूपेण पावनीं, वार्तालेखं विस्तृतं
कुर्याद् विष्णुपाठकः शुभम्। सर्वे मिलित्वा प्रगृह्णन्ति चित्राकर्षणकर्म च चलचित्रलेखने सर्वं यथा योगं परिकल्पयेयुः। एत्येतानि पत्राणि विनिवेद्य भवतां सर्वेषामपि अस्य सत्रस्य मुख्यातिथिसहितानां हृद्यम् अभिनन्दनं स्वागतं। नमो वाक् धन्यवादाः। धन्यवादाः भवतेः बहुशः धन्यवादाः। महोदयः सविस्तरेण अस्मान् संस्थानस्य विषये तत्रत्य योजनाविषये पुनः अस्माकं सर्वेषां गुणानां विषये पङ्क्तिमाध्यमेन महोदयः प्रबोधितवन्तः। अतः महोदयानां बहुशः धन्यवादं व्यवहरामि। इदानीं समागतानां स्वागतं वयं स्वागतगीतमाध्यमेन कुर्मः। अतः तदर्थमेव अहं सुष्मा अग्रवाल भगिनीम् आह्वयामि। भगिनी आगत्य स्वागतगीतं प्रस्तौतु इति। जी महोदय, नमो नमः, सर्वेभ्यः नमो नमः, धन्यवादः। स्वागत गीतम्। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। गुरो गीर्वाणभाषायाः त्वदीयं स्वागतं कुर्मः। दिनं नो धन्यतममेतद् इयं मङ्गलमयी वेला। दिनं नो धन्यतमेतद् इयं मङ्गलमयी वेला। वयं यद्बालिका एते त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। न काचिद् भावना भक्ति न काचित् साधना शक्ति। न काचित् भावना भक्ति न काचित् साधना शक्ति। परम श्रद्धा सुमाञ्जलिभिः त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। किमधिकं ब्रूमहे श्रीमन् निवेदनमेतदेवैकम्। किमधिकं ब्रूमहे श्रीमन् निवेदनमेतदेवैकम्। न बाला विस्मृतिं नेयः त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। न धूपं दीपनैवेद्यं न किञ्चित् भक्तिसाहित्यं। न धूपं दीपनैवेद्यं न किञ्चित् भक्तिसाहित्यं। न पुष्पं चन्दनं श्रीमन् त्वदीयं स्वागतं कुर्मः। न पुष्पं चन्दनं श्रीमन् त्वदीयं स्वागतं कुर्मः। महामहनीय मेधाविन् त्वदीयं स्वागतं कुर्मः। गुरो गीर्वाणभाषायाः
त्वदीयम् कालेन प्रवर्तन्ते विचक्षणाः अर्थात् बुद्धिमन्तः जनाः गतस्य शोकं दुःखं च न कुर्वन्ति, भविष्यस्य चिन्तनम् अपि न कुर्वन्ति, सर्वदा वर्तमानं समयं दृष्ट्वा स्वकार्यं कुर्वन्ति। धन्यवादः। नमो नमः। धन्यवादाः। अस्मिन्नेव क्रमे इदानीं वयम् अग्रे चलामः। एकलगीतनिमित्तम् अहं शोभाराणी भगिनीम् आह्वयामि। भगिनी आगत्य एकलगीतं प्रस्तौतु। नमो नमः। ओम श्री गुरुभ्यो नमः। सर्वेभ्यः नमस्कारः। ॐ भद्रं कर्णेभिः शृणुयाम देवाः, भद्रं पश्येमाक्षभिर्यजत्राः, स्थिरैरङ्गैः सुष्ठुवागंसस्तनूभिः व्यशेम देवहितं यदायुः। स्वस्ति नः इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्ति शान्ति शान्तिः। मनसा सततं स्मरणीयं, वचसा सततं वदनीयं, लोकहितं मम करणीयं, लोकहितं मम करणीयं। न भोगभवने रमणीयं, न च सुखशयने शयनीयम्। अहर्निशं जागरणीयं, लोकहितं मम करणीयम्। न जातु दुःखं गणनीयं, न च निजसौख्यं मननीयम्। कार्यक्षेत्रे त्वरणीयं, लोकहितं मम करणीयम्। दुःखसागरे तरणीयं, कष्टपर्वते चरणीयम्। विपत्तिविपिने भ्रमणीयं, लोकहितं मम करणीयम्। गहनारण्ये धनान्धकारे बन्धुजनाये स्थिता गह्वरे, तत्र मया सञ्चरणीयम्, लोकहितं मम करणीयम्। मनसा सततं स्मरणीयं, वचसा सततं वदनीयम्, लोकहितं मम करणीयम्, लोकहितं मम करणीयम्। सर्वेषां कृते धन्यवादः। नमस्कारः। धन्यवादाः। सुमधुरं गीतं गीतवत्यै भगिन्यै बहुशः धन्यवादाः। धन्यवादः महोदय। इदानीं वयं हास्यरसस्य माधुर्यं
अनुभवामः। तदर्थमेव अहं पल्लवी भगिनीम् आह्वयामि। भगिनी आगत्य एकां हास्यकणिकां श्रावयतु। पल्लवी। नमो नमः। एकः जनकः अङ्कपत्रं दृष्ट्वा सक्रोधं पुत्रं प्रति आगच्छति। दिक् वत्स, किमिदम्? आङ्ग्लभाषायां 37, गणितविषये 35, विज्ञानविषये अपि 35, हिन्दीभाषायां 37 अङ्काः लब्धा त्वया? दिक् त्वां दिक्। माता पतिं प्रति आगच्छति। स्वामिन्, इदं पुत्रस्य अङ्कपत्रं नास्ति, इदं तु भवता अङ्कपत्रम् अस्ति। इदं मया अहतः पेटिकायां प्राप्तम्। धन्यवादः। बहु बहु धन्यवादः भगिनी, बहु बहु उत्तमं। साधुवादः। धन्यवादः। अस्तु, अस्मिन्नेव क्रमे वयम् इदानीम् अग्रे गच्छामः, हसन्तः भवामः। इदानीम् अहं कल्पना खोपे भगिनीम् आह्वयामि। भगिनी एकं संस्कृतं गीतं प्रस्तौति। कल्पना खोपे। आम्, नमो नमः पुनः। अहम् एकं संस्कृतगीतं गायामि। एतस्य गीतस्य प्रणेता महाबलेश्वर भट्टः। एतत् गीतम् अहं प्रस्तौमि। संस्कृतेन पाठनम्। भगिनी वीडियो ऑन करो। आम्। संस्कृतेन पाठनम् संस्कृताय जीवनम्। संस्कृतेन पाठनम् संस्कृताय जीवनम्। संस्कृतेन पाठनम् संस्कृताय अर्पणम्। एकैकपदमपि निक्षिपाम तत्पथे। प्रत्यूहकण्ठकम् उत्खनाम तत्पथे। लक्ष्यम् उन्नतं तदा प्राप्नुयाम तत्पथे। संस्कृतेन पाठनम् संस्कृताय जीवनम्। संस्कृतेन पाठनम् संस्कृताय जीवनम्। संस्कृतेन पाठनम् संस्कृताय अर्पणम्। चिन्तितं व्रतमिदम् आचराम जीवने। स्वीकृतं व्रतमिदम् न त्यज्याम जीवने। परजनैरपि व्रतं कारयाम जीवने। संस्कृतेन पाठनम् संस्कृताय जीवनम्। संस्कृतेन पाठनम् संस्कृताय अर्पणम्। संस्कृतेन चिन्तनम् मानसोल्लासनम्। संस्कृतेन लेखनम् सर्वकार्यसाधनम्। संस्कृतेन भाषणम् भरतवर्षभूषणम्। संस्कृतेन पाठनम् संस्कृताय जीवनम्। संस्कृतेन पाठनम् संस्कृताय अर्पणम्। संस्कृताय अर्पणम् संस्कृताय अर्पणम्। संस्कृताय अर्पणम्। धन्यवादः पुनः। धन्यवादाः भगिन्यै। इदानीम् अस्मिन्नेव क्रमे अहं शिवाङ्गी भगिनीम् आह्वयामि। भगिनी आगत्य वस्तूनां परिचयं करोति। शिवाङ्गी। भगिनी भवती म्यूट् अस्ति। पुनः भवत्याः कैमरा अपि विपरीतम् अस्ति। सम्यक् करोतु। स्क्रीन् सम्यक् नास्ति। नमस्कारः सर्वेभ्यः। दृश्यते? भगिनी स्क्रीन् भवती सम्यक् करोतु। विपरीतम् अस्ति। एवम् अस्ति। सम्यक् करोतु। इदानीं आमाम्
आमाम्। नमस्कारः सर्वेभ्यः। मम नाम शिवांगी। अहम् उत्तरप्रदेशे लखनौ नगरे निवसामि। अहं वस्तूनां परिचयं करोमि। एषः हस्तः, एषः कर्णः, एषः शिरः, एषः चषकः, एषः अङ्गुलिः, एषा छुरिका, एषा मापिका, एषा नासिका, एषा लेखनी, एषा अग्निपेटिका। एतत् मुखम्, एतत् नयनम्, एतत् उपनेत्रम्, एतत् पुस्तकम्, एतत् कन्दुकम्। धन्यवादः। धन्यवादाः भगिन्यै। वयं तु पाठयामः, किन्तु यदा छात्राः अपि पाठयन्ति तदा एव अस्माकं यद् अस्माकं विश्वासः भवति, जनाः संस्कृत पठेयुः वदेयुः, तदा विश्वासः सः विश्वासः दृढः भवति। धन्यवादाः। इदानीम् अस्मिन्नेव क्रमे अहं परस्परं सम्भाषणं कर्तुं वाणी मलन भगिनीं च आह्वयामि। आगच्छन्तु भगिनी। मलन भगिनी, सुनीता भगिनी म्यूट करोतु। नमस्ते वाणी भगिनी। सुनीता भगिनी म्यूट करोतु। वाणी भगिनी म्यूट अस्ति भवती। वदतु भगिनि। नमः सर्वेभ्यः। अहो भगिनी, आगच्छतु भगिनी। किं कुर्वती अस्ति भवती? अहं पाकार्थं शाकानि कर्तयन्ती अस्मि। ओहो, एव वा? अस्तु, अहम् अत्र एव उपविशामि। तिष्ठतु, कटं ददामि। मास्तु, अहम् एवमेव उपविशामि, एवमेव सम्भाषणं कुर्मः। तथैव भवतु। किं भो, कः विशेषः? अद्य मम अनुजः भोजनार्थम् आगच्छति। तस्य पत्नी एव आगच्छति। एवं वा? तर्हि विशेषः कः पाकः करणीयः? किं करोति? आलुकानि सन्ति खलु, आलुकैः क्वथितं करोमि। एषः कूष्माण्डः किल कूष्माण्डः तेमनं करोमि। सर्वं कर्तुं शक्यते। भवती सर्वं कर्तुं शक्नोति? मिष्टान्नं किमपि करोति? आम्, तत्तु करणीयमेव खलु। लड्डुकं करोमि इति चिन्तयामि, किन्तु तत् सम्यक् भवेत् वा न भवेत् एवं चिन्तयामि। तर्हि गृञ्जनकम् अस्ति खलु, गृञ्जनकेन हल्वा खाद्यं करोतु। तथैव करिष्यामि भगिनी। पायसं किमपि? पायसं कर्तुं शक्यते एवं, परन्तु मम अनुजः तद् न इच्छति, अतः न करोमि। रोटिकां करोति खलु? आम्, रोटिकां करणीया एव। रोटिकया सह शाकम् अपि करणीयम्। भवत्या गृहे कः पाकः भो? मम गृहे किं सामान्यपाकः? सत्यं, सर्वं गृहेषु प्रतिदिनं सामान्यपाकः एव। इदानीम् अहं गच्छामि। किमर्थं भो? भोजनं कृत्वा एव गच्छतु। नैव, इदानीं गन्तव्यं, पुनः आगमिष्यामि। सत्यं, ममपि बहूनि कार्याणि सन्ति। अनुजः अपि इदानीम् आगच्छेत्। शीघ्रं कार्याणि समापयामि। अस्तु भगिनी, मिलामः। राम राम। पुनर्मिलामः। राम राम भगिनी। धन्यवादः। धन्यवादाः भगिन्यैः। पाठयेम संस्कृतं जगति सर्वमानवान्, प्रापयेम भारतं सपदि परमवैभवं। सपदि परम वैभवम् इति पङ्क्तिमनुसरन्तीमहम्। अधुना सः समयः आगतः यस्य प्रतीक्षां वयम् औत्सुकेन कुर्वन्तः स्मः। अहं नादिकं विलम्ब्य
अहं साक्षात् अस्माकं मुख्यवक्ता महोदयं सादरं प्रार्थयामि। महोदयः आगत्य अस्माकं स्वमधुरवचोभिः अभिसिञ्चनं कुर्वन्तु इति मुख्यवक्ता महोदयाः। सादरं नमो नमः, धन्यवादः। शारदा शारदां भोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात्। अत्र समवेताः सम्माननीयाः आचार्याः, आयोजकमहोदयः तथा च श्रोतारः, संचालक महोदयाम् अहं भूयः धन्यवादम् अर्पयामि। अद्य वयं सर्वे संस्कृते जीविकानाम् अवसरः इति विषयम् अधिकृत्य किञ्चित् चिन्तनं करिष्यामि। यदा कदाचित् कश्चित् छात्रः संस्कृतं पठितुम् इच्छति तदा तस्य मनसि, तस्य परिवारे, समाजे च एकः प्रश्नः उद्भवति। संस्कृतं पठित्वा किं भविष्यति, का जीविका भविष्यति? प्रायः जनानां धारणा अस्ति अस्मिन् युगे संस्कृतं केवलं पूजापाठस्य, कर्मकाण्डस्य वा भाषा अस्ति, तस्याः आधुनिके युगे नास्ति कोऽपि उपयोगः। परन्तु मित्राणि, एषा धारणा भ्रान्ता, निराधारा च अस्ति। संस्कृतं न केवलं विश्वस्य प्राचीनतमा भाषा, वैज्ञानिकतमा च भाषा, अपितु इयं ज्ञानस्य, विज्ञानस्य, दर्शनस्य, कलायाः च अक्षुण्णः स्रोतः अस्ति। इयं न मृता भाषा, इयम् अमृता भाषा। युगे युगे नूतनान् अवसरान् जनयति इयं भाषा। आगच्छन्तु पश्यामः कथं वयं संस्कृताध्ययनेन उज्ज्वलं भविष्यं निर्मातुं शक्नुमः। पारंपरिकाः क्षेत्राः ये सर्वे जानन्ति एव, सर्वप्रथम तेषां क्षेत्राणां विषये एव वयं चर्चां करिष्यामः, ये परम्परागत संस्कृतज्ञेभ्यः उपलभ्यन्ते। सर्वसाधारणं सर्वसुलभं च शिक्षणक्षेत्रं, सर्वप्रमुखः सर्वसुलभश्च मार्गः अस्ति। पाठशालासु, महाविद्यालयेषु, विश्वविद्यालयेषु च संस्कृतस्य अध्यापकानां, प्राध्यापकानां महती आवश्यकता वर्तते। प्रशिक्षित स्नातक अध्यापकः, टीजीटी, प्रवक्ता, पीजीटी, सहायक प्राध्यापकः, एसोसिएट प्रोफेसर, प्राध्यापकः, प्रोफेसर इत्यादि पदानि प्राप्य युवकाः सम्मानजनकां जीविकां निर्मातुं शक्नुवन्ति। एतदर्थं शिक्षाशास्त्री, राष्ट्रीय पात्रता परीक्षा, नेट, सेट तथा विद्यावारिधि, पीएचडी इत्यादयः उपाधयः भवतां साहाय्यं करिष्यन्ति। द्वितीयं स्वतन्त्रं वृत्तिक्षेत्रम् अस्ति, पौरोहित्यं, कर्मकाण्डश्च। यज्ञादिकर्मणि संस्काराश्च भारतीय समाजस्य अभिन्नम् अङ्गम्। एकः सुशिक्षितः, शुद्धोच्चारणसमर्थः, शास्त्रज्ञः पुरोहितः समाजे महत् गौरवं, पर्याप्तं धनं च प्राप्नोति। इदम् एकं स्वतन्त्रं वृत्तिक्षेत्रम् अस्ति। एवं पूर्वे चर्चा अभवत् आयुर्वेदः तथा योगः। शरीरमाद्यं खलु धर्मसाधनम्। आयुर्वेदस्य समस्ताः मूलग्रन्थाः संस्कृते एव सन्ति। चरकसंहिता, सुश्रुतसंहिता वा पठित्वा कश्चित् कुशलः वैद्यः VAMS कोर्स द्वारा भवितुं शक्नोति। तथैव महर्षि पतञ्जलेः योगसूत्राणि पठित्वा कश्चित् योगप्रशिक्षकः भवितुम् अर्हति। योगप्रशिक्षणार्थम् अपि बहुषु विश्वविद्यालयेषु, महाविद्यालयेषु पाठ्यक्रमः सञ्चालितः अस्ति। अद्यत्वे भारते विदेशेषु च महती प्रसिद्धिः अपेक्षा च वर्तते योगस्य। इदानीम् आधुनिकक्षेत्राणि कथं वयं संस्कृतज्ञाः, संस्कृतध्येताराः जीविकां प्राप्तुं शक्नुवन्ति। इदानीं तानि नूतनक्षेत्राणि पश्यामः। आधुनिक युगे संस्कृत अध्येतृभ्यः उद्घाटितानि सन्ति प्रशासनिकसेवाः। लोकसेवा आयोगस्य अर्थात् UPSC परीक्षासु संस्कृतम् एकं वैकल्पिक विषयरूपेण स्वीकर्तुं शक्यते।
अयं विषयः अङ्कप्रदायकं मन्यते, स्कोरिंग सब्जेक्ट इति मन्यते। अनेके छात्राः संस्कृतं स्वीकृत्य IAS, IPS, IFS, IRS इत्यादिषु उच्चपदेषु नियोजिताः सन्ति। उत्तरप्रदेश संस्कृत संस्थानं संस्कृतछात्राणां कृते निःशुल्क संस्कृत सिविल प्रशिक्षणम् अपि ददाति। तेषु प्रशिक्षणेषु 45 अधिक छात्राः इदानीं चयनिताः सन्ति। एवं संगणकशास्त्रं तथा तंत्रज्ञानं वयं सर्वे वारं वारं वार्तां कुर्मः कि संस्कृतं संगणकस्य कृते महत्वपूर्णा भाषा अस्ति, सर्वोत्तमा भाषा अस्ति, परन्तु कोऽपि जानाति यत् संस्कृतमाध्यमेन संगणक कोर्सं वयं कुतः कर्तुं शक्नुमः, न जानाति कोऽपि। अहं मन्ये, अपि तु केचन जनाः जानन्ति एव। तिरुपतिस्थ राष्ट्रीय संस्कृत विश्वविद्यालयः BSc संस्कृत, क्षम्यतां, BCA इन संस्कृत इति नामधेयम् एकं पाठ्यक्रमं सञ्चालयति। संगणकशास्त्रं तथा तन्त्रज्ञानम् इति अनयोः समायोजनेन एकं स्नातकस्तरीयः पाठ्यक्रमः अस्ति। महर्षि पाणिनेः व्याकरणस्य नियमाः, अल्गोरिदम, कंप्यूटरस्य संगणकस्य अल्गोरिदम इव पाणिनेः नियमाः अपि सन्ति, तेषां शोधः एव। अतः विषये भविष्ये कंप्यूटेशनल लिंग्विस्टिक, AI इत्युक्ते आर्टिफिशियल इंटेलिजेंस, कृत्रिम बौद्धिकता, नेचुरल लैंग्वेज प्रोग्रेसिंग NLP इत्यादिषु क्षेत्रेषु संस्कृतज्ञानां महती आवश्यकता भविष्यति। प्रयासस्य आवश्यकता अस्ति। पत्रकारिता माध्यमं च, दूरदर्शने, आकाशवाण्यां च संस्कृत समाचारः वाचकानाम्, उद्घोषकाणां च आवश्यकता भवति। अनेकाः संस्कृत पत्रिकाः, वार्तापत्राणि च प्रकाश्यन्ते, यत्र संपादकाः, लेखकाश्च आवश्यकाः। चलचित्र जगति, दूरदर्शन धारावाहिकेषु च रामायण, महाभारतादि पौराणिक कथानाम् आधारेण पटकथालेखनं, स्क्रिप्ट राइटिंग भवति। संवादलेखनाय च संस्कृतज्ञाः अपेक्ष्यन्ते। मम एकं मित्रम् अस्ति, तस्य पितामहः संस्कृतस्य विद्वान् आसीत्। सः बॉलीवुड इति केषुचित् चलचित्रेषु स्वकीयं वाणीं दत्तवान्। यथा हम साथ साथ हैं इत्यस्य ये रामायणस्य, रामचरितमानसस्य पङ्क्तयः सन्ति, तेषामेव वचसि वयं संस्कृतज्ञाः तत्रापि गन्तुं शक्नुवन्ति। अनुवादक्षेत्रेपि संस्कृतस्य अमूल्यानां ग्रन्थानाम् आङ्ग्लभाषायां, हिन्दीभाषायाम्, अन्यवैदेशिकभाषासु च अनुवादस्य कार्यं महत्त्वपूर्णम् अस्ति। अनेकाः प्रकाशनसंस्थाः, सर्वकारीयविभागाः, दूतावासश्च एम्बेसी अनुवादकान् नियोजयति। पर्यटनक्षेत्रे विदेशीयपर्यटकेभ्यः गाइड रूपेण, मार्गदर्शक रूपेण अपि कार्यं कर्तुं शक्यते। एवं च विधिक्षेत्रे प्राचीन भारतस्य धर्मशास्त्रं, न्यायव्यवस्था च अद्यत्वे अपि विधिविशेषज्ञेभ्यः शोधस्य विषयः। अतः विधिक्षेत्रे अपि संस्कृतज्ञानाम् उपयोगिता वर्तते। भारतस्य विदेशे च विभिन्न संग्रहालयेषु शोधसंस्थाने लक्षशः पाण्डुलिपयः, अलभ्यः पाण्डुलिपयः सुपिताः सन्ति। तासां संरक्षणं, संपादनं, प्रकाशनं च एकं विशिष्टं कार्यम् अस्ति, यत्र केवलं संस्कृतज्ञानाम् एव प्रवेशः सम्भवति। पाण्डुलिपि तु संस्कृतभाषायामेव सन्ति अधिकाः। मित्राणि, इमे केचन मार्गाः सन्ति यत्र यत्र ज्ञानस्य, विवेकस्य, संस्कृतेश्च आवश्यकता अस्ति।
तत्र संस्कृतज्ञस्य स्थानम् अस्ति, आवश्यकता अस्ति, आत्मविश्वासस्य सम्यक् दिशानिर्देशस्य च आवश्यकता अस्ति। स्वभाषां स्वसंस्कृतिं च प्रति हीनभावनां त्यक्त्वा गौरवम् अनुभवन्तु। संस्कृतं केवलम् उपाधिपत्राय मा पठन्तु, अपि तु ज्ञानमार्गाय, व्यक्तित्वविकासाय, जीवननिर्माणाय च पठतु। स्मर्यताम्, उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः, न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः। अतः उत्तिष्ठत, जाग्रत, प्राप्य वरान् निबोधत। संस्कृतं पठित्वा स्वस्य, समाजस्य, राष्ट्रस्य च गौरवं वर्धयन्तु। भवतां सर्वेषां भविष्यं मङ्गलं भूयात् इति कामनया अहं विरमामि। एवं कोऽपि प्रश्नः अस्ति तर्हि निःसङ्कोचं प्रस्तोतु, अहम् उत्तरामि। अथवा अत्र एकं माइक्रोसॉफ्ट फॉर्म इत्यस्य लिङ्कम् अपि प्रेषयामि, यतोहि सञ्चालकमहोदयः इच्छन्ति समयाभावेन यदि कोऽपि प्रश्नः मनसि आयाति सत्रस्य अन्ते अपि, तर्हि भवान् तत्र स्थापितुं शक्नोति। अहम् उत्तरामि। प्रेष्यते महोदय? आम्, वदन्तु अञ्जलि महोदय। अवदतु महोदय। अभवत् महोदय। अस्तु अस्तु, सा वदति प्रेषयतु, लिङ्क् प्रेषयतु, एतद्वदति सा। अस्तु, अहं भवतीं प्रेषयामि वाट्सप् माध्यमेन। जयतु संस्कृतं, जयतु भारतम्। धन्यवादः। धन्यवादाः महोदयेभ्यः। महोदयः यथा अद्यतनविषयः अस्ति संस्कृते जीवकानाम् अवसरः इत्यस्मिन् विषये महोदयाः विस्तरेण अस्मान् प्रबोधितवन्तः। यथा महोदयः उक्तवान् यत् शिक्षणसंस्थासु वयं गन्तुं शक्नुमः, पुनः पुरोहितकर्मकाण्ड वयमपि कर्तुं शक्नुमः, पुनः आयुर्वेदं स्वीकृत्य अपि वयं जीविकोपार्जनं कर्तुं शक्नुमः, योगम् एतादृश, पुनः IAS PCS अपि तत्र विकल्पविषयरूपेण संस्कृतं जनाः पठन्ति, तत्रापि वयम् इदानीम् उच्चपदेषु गन्तुं शक्नुमः। एतस्मिन् विषये महोदयः अस्मान् सविस्तरेण प्रबोधितवन्तः। सर्वदा सर्वेषां मनसि अपि भवति यद् वयं संस्कृतं पठामः चेत् किमर्थं पठामः, संस्कृतपठनेन कः लाभः इति विषये इदानीं महोदयः अद्य सर्वेषां मनसि ये केऽपि प्रश्नाः आसन् तेषां सर्वेषां प्रश्नानाम् उत्तरं महोदयः अस्माकं पुरतः उपस्थापितवान्। अतः महोदयेभ्यः अहं बहुशः धन्यवादं व्यवहरामि। महोदयः भवान् पुनः अपि अस्माकं कार्यक्रमे आगच्छन्तु इति प्रार्थयामि, विनिवेदयामि च। पुनश्च इदानीम् अस्मिन्नेव क्रमे धन्यताम् आविष्कर्तुम् अहम् उत्तरप्रदेश संस्कृतसंस्थानस्य प्रशिक्षिका अनीता वर्मा भगिनीम् आह्वयामि। आगतानाम् अतिथीनां धन्यताम् आविष्करोतु इति अनीता वर्मा भगिनी। धन्यवादः भगिनी। अस्तु, धन्यवादज्ञापनाय आहूता अहं। सर्वेभ्यो नमः। ध्वनिः आयाति? चलचित्रमपि उद्घाटयतु कृपया। उद्घाटितमस्ति चलचित्रमपि। भगिन्याः अन्यत्र अस्ति चित्रं, अन्यस्मिन् माध्यमेन वदति अतः। अस्तु अस्तु अस्तु, सर्वेभ्यः नमः। उत्तरप्रदेश संस्कृत संस्थानेन ऑनलाइन प्रशिक्षण पाठ्यक्रम निर्माण योजनायाः अंगत्वेन संचालितानां प्रथम द्वितीय स्तर संस्कृत भाषा शिक्षण कक्षाणां माध्यमेन समापन सत्रं समाचर्यते। अस्तु, तस्य अंतर्गतम् आयोजिते कार्यक्रमे अस्मिन् भवतां सर्वेषां हार्दं स्वागतम् अभिनन्दनं च। अस्माकं सौभाग्यं यत्
संस्कृतस्य परम विद्वांसः देहलीतः राजकीय उच्च माध्यमिक बालविद्यालयस्य आचार्यः लव शुक्ल वर्याः अस्मन् मध्ये समागताः सन्ति। इमे महोदयाः अस्मान् प्रेरयितुं स्वामूल्यसमयम् अस्मभ्यं प्रदत्तवन्तः। तेषां कृते वाक्पुष्पैः हार्दं धन्यवादं वितनोमि। सत्रस्य प्रेरणादायकेभ्यः अस्मत् संरक्षकेभ्यः मान्यनिदेशकेभ्यः विनय श्रीवास्तव महोदयेभ्यः हार्दं धन्यवादं वितनोमि। संस्थानेन सञ्चालितायाः समग्र संभाषण योजनायाः यः सहायं करोति तस्मै प्रधान सहायकेभ्यः श्री भगवान सिंह महोदयेभ्यः हार्दं धन्यवादं वितनोमि। समग्रे प्रशिक्षणं येषां नेतृत्वे सम्पाद्यते तादृश प्रशिक्षण प्रमुखेभ्यः सुधीष्टकुमार मिश्र महाभागेभ्यः हार्दं धन्यवादं वितनोमि। योजना समन्वयने, कक्षा प्रबंधने, प्रशिक्षण प्रबंधने च नितरेभ्यः प्रशिक्षण समन्वयकेभ्यः श्री धीरज मैथाणी, श्री दिव्यरंजनः, सुश्री राधा शर्मा इति एतेभ्यः हार्दं धन्यवादं वितनोमि। कार्यक्रमे मंगलाचरणं, गीतिका, प्रतिभा प्रदर्शनम् इति एतेषु भागग्रहणं ये कृतवन्तः तेभ्यः शिक्षार्थिभ्यः अन्येभ्यः उपस्थितेभ्यः योजनायाः अस्याः प्राणभूतेभ्यः शिक्षार्थिभ्यः अन्यसामाजिकेभ्यः च हार्दं धन्यवादं वितनोमि। पौनपुण्येन पुनरेकवारं सर्वेभ्यः सादरं धन्यवादः नमामि। भगिन्याः कृते अहं धन्यवादं करोमि। धन्यवादाः भगिनी। कार्यक्रमाः सम्पूर्णतां याति। सत्रमिदं भवतां समागतानां समुपस्थितानां प्रतिभागिनां सहभागितया ज्येष्ठानां मार्गदर्शनेन शिक्षक बान्धवानां सहयोगेन च सम्पन्नम्। तावताहं शान्तिमन्त्राय प्रशिक्षिका दीपमाला भगिनीम् आह्वयामि। भगिनी आगत्य शान्तिमन्त्रम् आचरन्तु इति दीपमाला भगिनी। अस्तु, धन्यवाद भगिनी। सर्वेभ्यो नमो नमः। वर्णानामर्थसङ्घानां रसानामछन्दसामपि मङ्गलानां च करतारौ वन्दे वाणी विनायकौ। वन्दे वाणी विनायकौ। ग्रामे ग्रामे नगरे नगरे विलसतु संस्कृतवाणी। सदने सदने जन जन वदने जयतु चिरं कल्याणी। सत्यशील सौंदर्य समीरा ज्ञान जलागतिसारा। छल छल कल कल प्रवहतु दिशि दिशि पावन संस्कृत धारा। पावन संस्कृत धारा। ओम सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। श्रद्धा धन्यवादाः। नमो नमः। इदानीं सूचनां प्रदातुम् अहं स्तुति गोस्वामी भगिनीम् आह्वयामि। भगिनी कृपया सूचनां प्रददातु।